ॐ ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। नमो नमः। अयम् अहमस्मि प्रवीणमणि त्रिपाठी। भवतां सन्निधौ आत्मनः परिचयपुरस्सरं भारतीयज्ञानपरम्परायाः विषये, तत्र भारतीयज्ञानपरम्परायां तन्त्रागमशास्त्राणां किं महत्त्वम् इति विषये किञ्चित् वच्मि। तावत् परिचयक्रमे मम प्रारम्भिकशिक्षा प्रयागस्थे महर्षि वेदविज्ञान विश्वविद्यापीठे संजाता। ततः प्रारम्भिकशिक्षाङ्गत्वेन ऋग्वेदस्य अध्ययनम् अहं कृतवान्। अपि च तत्र अध्ययनं कृत्वा काश्याम् आगते सति प्रथमा कक्षातः आरभ्य आचार्यकक्षापर्यन्तं सम्पूर्णानन्द संस्कृत विश्वविद्यालये नव्यव्याकरणम् अधिकृत्य अध्ययनम् अहं कृतवान्। ततः परं राष्ट्रीय संस्कृत संस्थानस्य लक्ष्मणपुर परिसरतः शिक्षाशास्त्रीति कक्षायाम् अध्ययनं सम्पाद्य श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठतः शिक्षाचार्योपाधिम् अङ्गीकृतवान्। ततः परं राष्ट्रीय संस्कृत संस्थानस्य लक्ष्मणपुर परिसरतः विद्यावारिधि इत्युपाधिं लब्धवान्। अपि च विविधेषु महाविद्यालयेषु शिक्षाशास्त्री कक्षायां 10-2000 अब्दतः आरभ्य अद्यावधिपर्यन्तम् अहम् अध्यापनकार्यं करोमि। सम्प्रति केन्द्रीय संस्कृत विश्वविद्यालयस्य जम्मूस्थस्य श्री रणवीर परिसरे शिक्षाशास्त्र विद्याशाखायाम् अध्यापनकार्यम् अहं करोमि। मम अभिरुचिः काव्यकवनेपि वर्तते। तत्र संस्कृतभाषायां, हिन्दीभाषायां, मातृभाषा भोजपुरी भाषायां च काव्यकवनम् अहं करोमि। विशेषतः भारतीयज्ञानपरम्परायां मदीया अभिरुचिः वर्तते, यतोहि अनेकानि वैज्ञानिकानि तत्त्वानि सन्निहितानि सन्ति अस्माकं भारतीयज्ञानपरम्परायां। तत्र विशेषतः आगमशास्त्राणि अथवा तन्त्रागमशास्त्राणि अस्माकं ज्ञानवैभवस्य आगाररूपेण सन्ति। तन्त्रागमशास्त्रे ज्ञानस्य अनेके विषयाः सन्निहिताः सन्ति। आगमस्य विषये स्वच्छन्दतन्त्रस्य उक्तिः वर्तते, आगमो ज्ञानमित्युक्तम् अनन्ताः शास्त्रकोटयः। अर्थात् आगमाः उत तन्त्राणि अनेकानि सन्ति। अतः आगमानाम् अध्ययनं सर्वेषां कृते, अथवा ये खलु संस्कृतज्ञाः सन्ति सर्वे एव आगमानाम् अध्ययनं कुर्युः इति आवश्यकम् अहं मन्ये। अपि च
उक्तमपि यत् आगमं विना या रहस्यात्मिका शक्तिः अस्ति, आगमं विना यत् रहस्यात्मकं ज्ञानं वर्तते तस्य उपलब्धिः भवितुं नार्हति। उक्तमपि तत्र ज्ञानस्य विषये यत् या शिवसत्ता वर्तते अथवा या शक्तिः सत्ता वर्तते, उभयोः मेलनस्य अथवा उभयोः एकत्वस्य ज्ञानोपलब्धिः तावत् ज्ञानशब्देन प्रयुक्तो भवति। गोपीनाथ कविराज महाशयेन लिखितमस्ति एकं पुस्तकं लुप्तागम संग्रहः। तस्मिन् लुप्तागम संग्रहे आगमतन्त्रोक्तस्य ज्ञानपादस्य एकः विशिष्टतमः श्लोकः प्राप्यते। शिवेन समवेताया शक्तिः ज्ञानात्मिका मला सैव ज्ञानमिति प्रोक्तं शास्त्रं तदनुमापकम्। अर्थात यानि खलु शास्त्राणि सन्ति तानि अनुमापकत्वेन तिष्ठन्ति। इदमित्थम् अस्ति अथवा इत्येव यथार्थज्ञानमस्ति इति वक्तुं न किमपि स्वतन्त्रं शास्त्रं वक्तुमर्हति। एतदर्थं चिन्मयं शास्त्रमस्ति तन्त्रागमशास्त्रम्। तत्र आगमस्य अर्थः एव भवति आ समन्तात् गमयति अर्थान् इत्यागमः। तत्र आगमः तन्त्रं च उभयोः प्रयोगः पर्यायत्वेन भवति। भारतीय ज्ञानपरम्परायां तन्त्रागमशास्त्रं यदस्ति तत्र भूगोल विषयकानि तत्त्वानि सन्ति, तत्र मात्रिका विषयकानि तत्त्वानि सन्ति, अपि च मात्रिकायाम् अथवा मात्रिकासु किं विज्ञानत्वमस्ति इति विषये विशिष्टतमं चिन्तनं प्राप्यते। यथा यदि कोऽपि वदति अक्ष, तर्हि अक्ष इत्यनेन वयं किं जानीमः? अर्थात अकारात् आरभ्य क्षकार पर्यन्तं ये खलु वर्णाः सन्ति ते तन्त्रागमेषु मात्रिकापदेन व्यवह्रियन्ते। तत्र याः खलु मात्रिकाः सन्ति तासां मात्रिकाणाम् अवस्थितिः अस्माकं शरीरावयवेषु कुत्र कुत्र अस्ति, मात्रिकाणां किं स्वरूपम् अस्ति अथवा कः वर्णः अस्ति, मात्रिकाणां प्रत्येकं मात्रिकाणां कस्य वर्णस्य अधिदेवता कः अस्ति इति तन्त्रागमेषु विद्यते। अपि च शिक्षण अधिगम परम्परायाः सरण्यां तावत् शिक्षक छात्र संबंधः कथं स्यात्, छात्राः शिक्षकं अथवा शिक्षकेन सह केन प्रकारेण व्यवहारं कुर्युः इति विषयेपि चन्द्रागम सम्मतं ज्ञानं प्राप्यते। चन्द्रागमे उक्तमस्ति यत् यो गुरुः स शिवः प्रोक्तः, यः शिवः स गुरुस्मृतः, गुरुर्वा शिव एवाथ विद्याकारेण संस्थितः। अर्थात गुरौ शिवे अथवा ज्ञाने भेदः नास्ति। अर्थात ज्ञाने शिवे गुरौ च
अन्योन्य अन्योन्याभावः वर्तते, अत्यन्तम् अत्यन्तान्तरङ्गता वर्तते। अतः वक्तुं शक्नुमः यत् यद् ज्ञानमस्ति तत् ज्ञानस्वरूपमेव शिवः अस्ति, तथा च यः शिवः अस्ति तत् शिवस्वरूपः एव गुरुः अस्ति। अतः गुरौ शिवे ज्ञाने च न कोऽपि भेदः। अनेकानि तत्त्वानि तावत् सन्ति तन्त्रागमेषु, अपि च यथा मम जिज्ञासा भारतीयज्ञानपरम्परायाः अनेकेषु शास्त्रेषु भवति अस्त्यपि, तत्र योगमधिकृत्य श्रीमद्देवी भागवते अथवा श्रीमता वासुदेवशरण अग्रवालेन लिखितमस्ति पाणिनीयकालीन भारत। तत्र पाणिनीयसूत्राण्यधिकृत्य अस्माकं भारतीय भूगोलस्य चिन्तनं प्राप्यते। तत्र यथा किञ्चिदहं वच्मि, यथा पञ्चनद शब्दः अस्ति, तत्र पञ्चनद इति शब्दस्य प्रयोगः भवति पंजाब इति राज्यस्य कृते, किन्तु पञ्चनद्यः तत्र प्रवहन्ति इति अनेके जनाः न जानन्ति। अपि च वेदेष्वपि उक्तमस्ति पञ्चनद्यः सरस्वती इति मन्त्रेण ज्ञायते यत् अस्माकं भारतभूः अस्ति, यत्र पञ्चनद प्रदेशात्मकम् एकं स्थानमपि विद्यते। अपि च यथा चंद्रभागा नदी वर्तते, किन्तु चंद्रभागा नदी द्वारा अस्माकं परिचयः भवति यत् भारतदेशस्य एका वैदिकी नदी अस्ति चंद्रभागा या चंद्रपुत्री अस्ति, किन्तु चिनाब इति नाम्ना सा प्रसिद्धा। किन्तु चिनाब इत्यनेन भारतीय ज्ञानपरम्परायां यादृशं वर्णनं प्राप्यते चंद्रभागायाः, तादृशं वर्णनं लोके न प्राप्यते। एतदर्थं भारतीयज्ञानपरम्परायाः अथवा भारतीयविद्यासु यदस्ति तन्त्रागमविद्या, तत्र अनेकानि स्थानानि सन्ति यत्र ज्ञानात्मकानि तत्त्वानि निहितानि सन्ति। अस्तु इत्युक्त्वा अहं विरमामि। नमो नमः।